प्रिय भक्तों, अगर आपके शत्रु आपको सता रहे हैं और आप पर किसी ने प्रेत बाधा करवा दी है या कोई तांत्रिक क्रिया करवा दी है, तब श्री बगलामुखी माता का यह कवच आपके लिए विशेष रूप से फलदायक सिद्ध हो सकता है। इस कवच के सुनने मात्र से आपके शत्रुओं का सर्वनाश होता है और श्री बगलामुखी माता स्वयं आपकी रक्षा करती हैं। यह कवच अत्यंत शक्तिशाली है। इस कवच के सुनने मात्र से श्री बगलामुखी माता आपके सर्व कष्टों को हर लेती हैं और आप पर जो भी बाधा आने वाली होती है उसको पहले श्री बगलामुखी माता से होकर गुजरना पड़ता है और श्री बगलामुखी माता आपकी सर्व बाधाओं को काट देती हैं और आपका जीवन सर्व मंगलमय हो जाता है। विलंब ना करते हुए इस स्त्रोत के पाठ को प्रारंभ करते हैं। इसको ध्यान पूर्वक सुने। ओम अस्य श्री बगलामुखी कवच मंत्रस्य नारद ऋषिः अनुष्टुप छन्दः श्री बगलामुखी देवता स्तंभन विनाशनार्थं विनियोगः। शिरो में बगलामुखी पातु सर्वदा शिवा ललाटं नित्यमेवासि स्तंभिनी सर्वकर्मसु। नेत्रे द्वे मोहिनी देवी श्रोत्रे मे च महाबला नासिकां नीलवर्णा च वदनं वाक्यस्तंभिनी मम। जिह्वां च मन्त्रणी देवी कंठं पातु सदा शिवा स्कन्धो मे संहरन्ति च बाहु द्वौ विजयप्रदा। हृदयं स्तंभिनी पातु नाभिं मे च परात्परा कटिं पातु महाविद्या गुह्यं मे च महारथा। ऊरु पातु जपाकान्तिः जानुनी विजयप्रदा जंघे मे च महादेवी पादौ मे सुरपूजिता। सर्वांगं मे सदा पातु बगलामुखी रूपिणी मन्त्रराजप्रिया नित्यं कवचं श्रुत्वा यः पठेत् सप्तवारं पठेन्नित्यं सप्तवारं जपेत् तथा सप्तजन्मनिपातकं नश्यते नात्र संशयः। राजकार्ये विजयं यान्ति न्याये स्फुटवचो भवेत् शत्रवो नाशमायान्ति कवचस्य प्रभावतः। कवचस्य प्रभावतः। ॐ अस्य श्री बगलामुखी कवच मंत्रस्य नारद ऋषिः अनुष्टुप छन्दः श्री बगलामुखी देवता स्तंभन विनाशनार्थं विनियोगः। शिरो में बगलामुखी पातु सर्वदा शिवा ललाटं नित्यमेवासि स्तंभिनी सर्वकर्मसु। नेत्रे द्वे मोहिनी देवी श्रोत्रे मे च महाबला नासिकां नीलवर्णा च वदनं वाक्यस्तंभिनी मम। जिह्वां च मन्त्रणी देवी कंठं पातु सदा शिवा स्कन्धो मे संहरन्ति च बाहु द्वौ विजयप्रदा। हृदयं स्तंभिनी पातु नाभिं मे च परात्परा कटिं पातु महाविद्या गुह्यं मे च महारथा। ऊरु पातु जपाकान्तिः जानुनी विजयप्रदा जंघे मे च महादेवी पादौ मे सुरपूजिता। सर्वांगं मे सदा पातु बगलामुखी रूपिणी मन्त्रराजप्रिया नित्यं कवचं श्रुत्वा यः पठेत् सप्तवारं पठेन्नित्यं सप्तवारं जपेत् तथा सप्तजन्मनिपातकं नश्यते नात्र संशयः। राजकार्ये विजयं यान्ति न्याये स्फुटवचो भवेत्। शत्रवो नाशमायान्ति कवचस्य प्रभावतः, कवचस्य प्रभावतः। ॐ अस्य श्री बगलामुखी कवचमन्त्रस्य नारद ऋषिः अनुष्टुप् छन्दः, श्री बगलामुखी देवता, स्तंभन विनाशनार्थं विनियोगः। शिरो मे बगलामुखी पातु सर्वदा शिवा, ललाटं नित्यमेवासि स्तंभिनी सर्वकर्मसु। नेत्रे द्वे मोहिनी देवी, श्रोत्रे मे च महाबला, नासिकां नीलवर्णा च वदनं वाक्यस्तम्भिनी मम, जिह्वां च मन्त्रणी देवी, कण्ठं पातु सदा शिवा, स्कन्धो मे संहरन्ति च बाहु द्वौ विजयप्रदा, हृदयं स्तम्भिनी पातु नाभिं मे च परात्परा, कटिं पातु महाविद्या, गुह्यं मे च महारथा, ऊरु पातु जपाकान्तिः, जानुनी विजयप्रदा, जङ्घे मे च महादेवी, पादौ मे सुरपूजिता, सर्वाङ्गं मे सदा पातु बगलामुखी रूपिणी, मन्त्रराजप्रिया नित्यं कवचं श्रुत्वा यः पठेत्, सप्तवारं पठेन्नित्यं सप्तवारं जपेत् तथा, सप्तजन्मनिपातकं नश्यते नात्र संशयः, राजकार्ये विजयं यान्ति न्याये स्फुटवचो भवेत्। शत्रवो नाशमायान्ति कवचस्य प्रभावतः, कवचस्य प्रभावतः। ॐ अस्य श्री बगलामुखी कवचमन्त्रस्य नारद ऋषिः अनुष्टुप् छन्दः, श्री बगलामुखी देवता, स्तंभन विनाशनार्थं विनियोगः। शिरो मे बगलामुखी पातु सर्वदा शिवा, ललाटं नित्यमेवासि स्तंभिनी सर्वकर्मसु। नेत्रे द्वे मोहिनी देवी, श्रोत्रे मे च महाबला, नासिकां नीलवर्णा च वदनं वाक्यस्तम्भिनी मम, जिह्वां च मन्त्रणी देवी, कण्ठं पातु सदा शिवा, स्कन्धो मे संहरन्ति च बाहु द्वौ विजयप्रदा, हृदयं स्तम्भिनी पातु नाभिं मे च परात्परा, कटिं पातु महाविद्या, गुह्यं मे च महारथा, ऊरु पातु जपाकान्तिः, जानुनी विजयप्रदा, जङ्घे मे च महादेवी, पादौ मे सुरपूजिता, सर्वाङ्गं मे सदा पातु बगलामुखी रूपिणी, मन्त्रराजप्रिया नित्यं कवचं श्रुत्वा यः पठेत्, सप्तवारं पठेन्नित्यं सप्तवारं जपेत् तथा, सप्तजन्मनिपातकं नश्यते नात्र संशयः, राजकार्ये विजयं यान्ति न्याये स्फुटवचो भवेत्। शत्रवो नाशमायान्ति कवचस्य प्रभावतः, कवचस्य प्रभावतः। ॐ अस्य श्री बगलामुखी कवचमन्त्रस्य नारद ऋषिः अनुष्टुप् छन्दः, श्री बगलामुखी देवता, स्तंभन विनाशनार्थं विनियोगः। शिरो मे बगलामुखी पातु सर्वदा शिवा, ललाटं नित्यमेवासि स्तम्भिनी सर्वकर्मसु। नेत्रे द्वे मोहिनी देवी श्रोत्रे मे च महाबला। नासिकां नीलवर्णा च वदनं वाक्यस्तम्भिनी मम। जिह्वां च मन्त्रणी देवी कण्ठं पातु सदाशिवा। स्कन्धो मे संहरन्ति च बाहु द्वौ विजयप्रदा। हृदयं स्तम्भिनी पातु नाभिं मे च परात्परा। कटिं पातु महाविद्या गुह्यं मे च महारथा। ऊरु पातु जपाकान्तिः जानुनी विजयप्रदा। जङ्घे मे च महादेवी पादौ मे सुरपूजिता। सर्वाङ्गं मे सदा पातु बगलामुखी रूपिणी। मन्त्रराजप्रिया नित्यं कवचं श्रुत्वा यः पठेत्। सप्तवारं पठेन्नित्यं सप्तवारं जपेत् तथा। सप्तजन्मनिपातकं नश्यते नात्र संशयः। राजकार्ये विजयं यान्ति न्याये स्फुटवचो भवेत्। शत्रवो नाशमायान्ति कवचस्य प्रभावतः। कवचस्य प्रभावतः।